षाड्गुण्यमङ्गावलिः लोकेशः करणानीयस्मै मातं नेत्रनाथं स्तवः। अद्य 20तमः अङ्कः। 20तमः अधिकारः पठ्यताम्। 20तमो अधिकारः अधिकारः अस्ति। पठ्यताम्। परसूक्ष्माधियोगेन मुद्रितानपि लीलया मत्प्रयत् पराद्वैतं मनो नेत्रं महेशिकुः। स्थूल सूक्ष्म पर इति योगानां विवरणं भवता स्मृतं न वा? परयोगः, सूक्ष्मयोगः, स्थूलयोगः, बाह्यहोमादिकं स्थूलयोगः, सूक्ष्मः सूक्ष्मशरीरे कुण्डलिनी इत्यादि षडाधारेषु परयोगः। सूक्ष्मयोगेन भवति, सूक्ष्मयोगेन मृत्युञ्जयति, परयोगेन साक्षात् मृत्युजित एव भवति, अर्थात् शिवात्मैक्यं प्राप्नोति। अग्रे पठ्यताम्। उक्तं देवेन तत्सर्वं परिपृष्टं हि यन्मया अधुना श्रोतुमिच्छामि संख्योऽयं हृदि स्थितः। अच्छा, योगिन्यो मातरश्चैव शाकिन्यो बलवत्तरा कथं परपुरात्मानां सनादाकर्षयन्ति तः। तस्माच्च निर्गुणारन्ध्रः तासां प्रयोजनम्। अच्छा, किञ्चित् विरम्यतां, किञ्चित् मया पुस्तकम् आनीय। दिवाकर जी पृष्ठ संख्या किमस्ति? 424। 424।
हाँ जी, दिवाकर जी। जी जी श्री स्वामी। कस्माच्च निर्घृणा रौद्रः किं वतासां प्रयोजनम्। श्लोक संख्या ये श्लोक संख्या श्लोक संख्या तृतीयः विंशतितमे अधिकारे विंशति तृतीय श्लोक। विंशतितमे अधिकारे तृतीयः श्लोकः। योगिन्यो मादरस्यैव शाकिन्यो बलोत्तरा कथं पुरा प्राणान् क्षणादाकर्षयन्ति ता। जी ये कथम् आकर्षयन्ति प्राणान् आकर्षयन्ति इति पुराप्तोक्तं जी कथं कुर्वन्ति इति अग्रे वक्ष्यते। कस्माच्च निर्गुणा रौद्रा किं वा तासां प्रयोजनम्। योगिन्यः मातरः शाकिन्यः कथं परपुरात् प्राणात् आकर्षयन्ति किमर्थम् आकर्षयन्ति ते निर्घृणाः दयादिरहिता कथं भवन्ति तासां प्रयोजनं किमस्ति एतत् सर्वम् अशेषेण भगवान् वक्तुमर्हति। श्रीभगवान् उवाच पठ्यतां सुन्दरीपरीक्षानि रहस्यं परमाद्भुतम्। यथा प्राणान् जिघांसन्ति पशूनां पतिशासनात् रागद्वेष विमुक्तास्ता लोभमोहविवर्जिताः यागार्थदेवदेवस्य पशून् वै प्रोक्षयन्ति ताः न लोभेन न हिंसार्थं न चैव हि जिघांसया महाभैरवदेवस्य शासनं पालयन्ति ताः। इमाः योगिन्यः शाकिनी प्रवृत्तयः स्वातन्त्र्येण परप्राणाकर्षणादौ न प्रवृत्ताः किन्तु पतिना पशुपतेः शासनादेव कुर्वन्ति। महाभैरवदेवस्य शासनं पालयन्ति तदर्थं पशवः सृष्टाः स्वयमेव स्वयंभुव। अत्र पशवः भवन्ति ये मायाधः ये प्राण बुद्धि मन बुद्धि अहंकार इत्यादिषु परिमिताः त्रिगुणेषु ये वर्तमानाः त्रिगुणेन संकोचमापन्नाः पशवः भवन्ति। येषां शक्तयः भवन्ति ज्ञानेच्छा क्रिया इत्यादि ज्ञानेच्छा क्रियादि शक्तीनां पतिः भवति पत्युः शक्तयः भवन्ति। अतएव पत्युः शासनात् इमे निग्रहार्थं वा यद्वा कमपि प्रयोजन विशेषाय हिंसन्ति। न लोभेन न हिंसार्थं न चैव हि जिघांसया। ये यतो हि साक्षात् पतिः पतिना प्रेरिताः येषु व्यापारेषु इमाः शक्तयः शाकिन्यादयः प्रवृत्ताः सन्ति। अतएव तत्र स्वकीयम् एतासाम् आसां कश्चित् प्रयोजनं नास्ति। न तु लोभेन न तु हिंसार्थं न तु जिघांसया किन्तु केवलं महाभैरवस्य शासनमेव आभिः पाल्यते। तदर्थं पशवः सृष्टा स्वयमेव स्वयंभुव पशवः पतियागार्थम् उपयुक्ता न चान्यथा। अत्र पशु इत्यस्य अर्थान्तरो ये ग्राम्य अरण्याः या पशवः सन्ति तासाम् एव अत्र संकेतः वर्तते। तेषाम् अनुग्रहार्थाय पशूनां तु वरानने मोचयन्ति च पापेभ्यः पापौघान् छेदयन्ति ताः। तो आसां जिघांसया मारणेन पशूनां पशुपाशानां और पापानां छेदनं भवति। पापेभ्यः ते प्रमुच्यन्ते अनुग्रहो मुक्ति। पशूनां मोक्षः और मायोर्ध्वस्थितानां अणूनां सकलानां विज्ञानकलानां प्रलयकलानां मंत्राणां मंत्रमहेश्वराणां शाम्भवानां अंडजानां सर्वेषां
मोक्षः पृथक् पृथक् भवति। पशूनां पशुपाशात् मोचनमेव तावत् मोक्षः। नित्यं पशूनाम् उपयुक्तानां नित्यमूर्धगतिर्भवति। अत्रापि यदा परात्रिशिकायाम् आदौ मुख्यतस्तु परमेश्वरस्य अनुग्रहः एव प्रयोजनं भवति, अनुग्रहे एव प्रयोजनम्। तद्वत् इहापि निग्रहादि यत् निर्घणाः सन्ति, जिहान् सन्ति इत्यादि अत्र परिवादः मा भूत् इति कृत्वा तस्यापि तत्रापि शाकिनी प्रवृत्तीनां मोक्षे पशूनां पशुपाशात् मोक्षः, पाप्मनां पापौघानां छेदनं तावत् प्रयोजनं भवति। पार्वत्या यत् पृष्टं भगवत्या तद् नेत्रनाथः एवं समाददते। पशूनाम् उपयुक्तानां नित्यम् ऊर्ध्वगतिर्भवेत्, त्रिविधेन तु योगेन योजयन्ति शिवाख्यम्। डाकिन्याः शाकिनी इत्यादि परात्रिष अनेन ज्ञातमात्रेण ज्ञायते सर्वशक्तिभिः। शाकिनी कुलसामान्यम् इत्यादिवत् तत्सर्वम् इहापि तद्वदेव वर्तते। त्रिविधेन तु योगेन सूक्ष्म सूक्ष्म स्थूल परयोगेन योजयन्ति शिवाख्येन। कान् पशून् योजयन्ति। परेणैव हि सूक्ष्मेण स्थूलेन त्रितेन तु योजयन्ति। न चैवात्र घातयन्ति बलेन तात तेषां मारणं बलेन पशु इत्यादीनां घातः अत्र न अभिप्रेतं, किन्तु पशूनां निग्रहः एव अत्र अभिप्रेतमस्ति। यतश्च एवं योगिन्यः पशून् योजयन्ति। योगिनी इति पदस्य अर्थः भिन्नेषु कर्मेषु भिन्नं भिन्नं भवति। क्वचित् ब्राह्म्यादि मातराः योगिनी इति पदे निर्दिश्यन्ते, क्वचित् अस्माकं मते तु ये धातुनाथाः सन्ति। डाकिनी रागिणी लाकिनी कागिनी आगिनी सागिनी याकिनी इत्यादीनां सप्तधातूनां नाथाः योगिनी इति पदे निर्दिश्यन्ते। वासामुत्पुत्र्यः भवन्ति, भगिन्यः भवन्ति। यत्र भगिनी इति पदम् अत्र उल्लिखितं तत् आसामेव परिवारेषु या भगिन्यादयः भवन्ति तासाम् उल्लेखः। परस्सर्वात्मकोऽनन्तो निष्क्रियो निर्मलस्तु यः व्यापकः परमेशानः सर्वकारणकारणः सर्वभूतान्तरावस्थः सर्वानुग्रहकारकः सर्वात्मको विश्वाभेदी पराद्वैतस्वरूपकः अनन्तकालानवच्छिन्नः परः अध्वाद्यतीता तत्त्वातीता सर्वात्मकः विश्वाभेदी पराद्वैतरूपः सर्वात्मकः अनन्तः कालानवच्छिन्नः। अत्र अनन्त्यम् येषां मते केवलं कालेनैव कालानवच्छिन्नत्वम् एव अनन्त्यम् उक्तं। टीकायां नेत्रोद्योते निष्क्रियः सक्रमक्रियाशून्यः निर्मलः स्वरत्तात्मा अक्रमक्रियाशक्त्याद् निक्रान्तो मलो यस्मात् स एव हि स्वरूपगोपलया मलोल्लासकृत् मलास्पृष्टश्च व्यापको देशेन असङ्कुचितः परमेशानः स्वतन्त्रः अतएव सर्वेषां ब्रह्मादिकारणानां कारणम् अन्तरावस्थः प्रकाशविमर्शात्मरूपः तदुक्तं गीतासु। ये टीका उद्योतः प्राञ्जलं वर्तते सुबोधगम्यः केचित्सु स्थलेषु दुरूहः वर्तते अन्यत्तु सुबोधगम्यः। परमेशानः स्वतन्त्रः अतएव सर्वेषां ब्रह्मादिकारणानां कारणम् अन्तरावस्था प्रकाशविमर्शात्महृद्रूप ईश्वर सर्वभूतानां हृद्देशे वसति अर्जुन। यत्र काश्मीरकानां पाठः भिन्नं भवति गीतायाम्। अस्मदादीनां तु ईश्वर सर्वदेशानां हृद्देशे अर्जुन तिष्ठति एवं विधा पाठः वर्तते। तदा
एष एव च स्वाभेदप्रथात्मकं प्रथात्मानं सर्वेषाम् अनुग्रहं करोति। एतावता ब्रह्मादिकारणानाम् अंतरावस्था सर्वकारणकारणं सर्वभूतान्तरावस्था सर्वभूतान्तरावस्था यद्वा अर्थान्तरोऽयन्तर्यामितया पृथिव्यादिभूतेषु अनुगतः व्याप्तः सर्वानुग्रहकारकः। एतस्मिन्नेव नियुक्तास्ता निर्मला विगतक्लमाः निर्मला विगतक्लमाः एकीभावम् अनुप्राप्य न वियुक्ताः कथंचन। तस्मिन्नेव नियुक्ता ता निर्मलाता समाविष्टाः ता शक्तयः न वियुक्ता कथंचन ता तेषु एव एकीभावम् अनुप्राप्य एकीभावं प्राप्ताः। यतो हि यथा सर्वभूतान्तरावस्था सर्वानुग्रहकारकः ईश्वरः तद्वत् ईश्वरशक्तिश्च तद्भावं प्राप्ताः एकीभावम् अनुप्राप्य न वियुक्ताः कथंचन। तत्शक्तौ तु विलीनास्था इच्छारूपेण संस्थिता ज्ञानोदकर्षा क्रियावस्था यागयोगावधूतिका। इच्छारूपेण इति अविकल्प संविदस्फारेण ज्ञानोत्कर्षा क्रियावस्था ज्ञानेद्धाः ज्ञानेन समिद्धाः क्रियास्फारनिष्ठाः यागः परमेशाय पशुनिवेदनम्। यागः यदा यज्ञे पशुनिबन्धनं भवति निरूढपशुबन्धनं तदैव तान्त्रिके आगमेषु तस्य पर्यायाः सन्ति। यागः परमेशाय पशुनिवेदनं पशुत्वनिवेदनम् इति श्रेष्ठतरः। योगः परमशैव्यापत्तिः। ताभ्याम् अवहतं धूतं कंपो यास्यां तास्तथा निश्चल तदैक्यमय्यः। अवधूतिका अत्र धूयकम्पने इत्यनेन धूतम् इत्यस्य सिद्धीकृतम्। यागयोगावधूतिका तदभावं तु समास्थाय तदरूपं योजयन्ति यान् तेव मुक्ता शिवभूतास्तु शिवशक्त्या शिवेरिता निर्मला शिवरूपस्तु तत्प्रभावात् भवन्ति च। अत्र ते अर्थात् पशवः ये साधारणतया यान् जिघांसन्ति पशून् मारयन्ति तत् रुद्रशक्तयः पशुपतिना प्रेरिताः वस्तुतः तान् अनुगृह्णन्ति। अत्र हननं नाम तत् प्राणादिविच्छेदः नास्ति किन्तु पशुभावस्य विच्छेदः पाप्मनां व्याघातः वर्तते। देहस्थितैरेव दीक्षितैः तथा वै योगी योगेन शिवत्वम् उपयन्ति। तदनन्तरं तथा योगेन दीक्षायां शिवत्वम् उपलभ्यते। यथा योगमार्गे ये दीक्षिताः तेन शिवत्वं प्राप्तिर्भवति योगिने तथा वे योगी योगेन शिवत्वम् उपयन्ति। तेनां पशवः यथा योगिनः योगमार्गे दीक्षाः शिवत्वं प्राप्नुवन्ति तथा तेऽपि आगमिकाः पशुपाशं छित्त्वा चण्डीश स्वरूपकरणेन चण्डीश नाम कश्चित् तत्र भवति के भवनं योगिनीनां योगेन चण्डीश स्वरूपकरणेन तेषां चण्डीश स्वरूपं प्राप्नुवन्ति। तदनन्तरं ते शिवत्वं प्राप्नुवन्ति। तेषामपि शिवत्वं भवति। पशूनां शिवत्वप्राप्तिः एवं भवति। शिवत्वप्राप्तिः यावत्तु सामान्यं योगिनामपि सामान्यं पशूनामपि सामान्यम्। अत्यन्तमलिनस्यास्य पूर्वोक्तस्याधिकारिणः मलप्रध्वस्तरूपस्य नैर्मल्यं व्यञ्जयन्ति ताः। तर्हि योगीषु पशुषु वा कः भेदः? यदि योगिनः अपि यथा योगिनः शिवत्वम् उपयान्ति तथैव यदि पशवः अपि उपयान्ति तर्हि योगिनः पशुतुल्या पशवश्च योगिनः न हि अत्यन्तमलिनस्य
अस्य पूर्वोक्तस्य अधिकारिणः योगे मलादिभिः वर्जितस्यैव अधिकारः भवति और ये अत्यंत मलिमसाः सन्ति आणवादिमलेभ्यः ये अत्यधिकाः दूषिताः और ये मलप्रध्वस्त रूपस्य निर्मलं व्यञ्जयन्ति ताः शक्तयः योगिन्यः तेषां पशूनाम् आदौ मलं अपाकुर्वन्ति मूलच्छेदेन तेषां हि जिघंसन्ति मलत्रयम् तो यतो हि तेषां मूलम् अर्थात् तेषां पशुत्वमूलं किं भवति मलत्रयमेव मूलस्य मूलच्छेदेन तेषां मलत्वमेव मूलच्छेदेन तेषां किं भवति मलत्रयं जिघांसन्ति मलत्रय विमुक्तस्य शरीरं न प्ररोहति मलत्रयेन विमुक्तस्य तस्य पुनः देहाभिमानं न भवति दीपवद् योजनं तस्य पशोर्नैव हि घातनं तो तत्र दीपवत् योजनं भवति यथा दीपेन दीपः प्रज्वाल्यते यथा दीप इत्यादि दीप तैल पात्रं वर्तिका इत्यादीनां संयोजनेन दीपः ज्योतिः प्रज्वाल्यते तद्वत् एतेषां सर्वेषां संयोगेन योजनं तस्य पशुर्नैव हि घातनं तत्र पशूनां घातनं यथा पशुव यज्ञेषु वैदिके यज्ञे पशूनां विशंसनं भवति तद्वदत्र नास्ति अत्र पशूनां घातनं नाम पशुपाशस्य त्रोटनं मुख्यं भवति व्यापकेन स्वरूपेण स्वशक्ति विभवेन च त्रोटयन्ति पशुः पाशान् शरीरं येन नश्यति येन शरीरं नश्यति शरीरारंभ हेतुः मलत्रयं नश्यति शरीरेण पुनश्चेन मोक्षणं नैवारणं तो शरीरेण देहाभिमानस्य नाशनेन देहाभिमानस्य निराकरणेन यत् मोक्षः भवति तत् मरणं या मारणं न भवति अतएव इवापि ये स्थूलेक्षिकया शाकिन्याः बलवान् मातरः इमाः पशून् घातयन्त्यः प्रदीयन्ते किन्तु वस्तुतः एतेषां घातेऽपि अनुग्रहः एव पशूनां मारणं यथा यज्ञादौ पशवः विशिंशन्ते तद्वत् तत् मारणं न भवति दृढप्ररूढपाशस्य बद्धस्य पुरुषस्य यः योगस्तु शरीरेण मरणं तद्विदुर्बुधाः यदि कदाचित् एवं स्यात् यत् शाकिन्याः और इमे मातरः मारयन्ति एव तत् मोक्षणम् अत्र विपरीतं न तु मारणं किं नाम मारणं दृढप्ररूढपाशस्य बद्धस्य पुरुषस्य यः पाशेन बद्धः अत्र पाश इत्यनेन कंचुकपञ्चकस्य विपाश इति पदेन ग्रहणं भवति पाशुपतेषु घृणालज्जा भयं शोकं जुगुप्सा चेति पञ्चमी पाशुपतानां पञ्चपाशाः सन्ति जुगुप्सा चेति पञ्चमी जातिं कुलं च शीलं च अष्टौ पाशा प्रकीर्तिता एभ्यः पाशेभ्यः निबद्धस्य पुरुषस्य यत् शरीरेण वियोगः भवति शरीरेण पार्थक्यं भवति तस्य नाम मरणं तादृशं मरणं योगिनीनां यत् अनुग्रहः भवति तत्र न भवति एवं परप्रकाशस्तु सूक्ष्मश्चैवाधमुच्यते ये परमार्थदृष्ट्या शाकिनी प्रवृत्तयः योगिन्यः ताः सर्वा परमेश्वरेण पतिना पशुपतिना प्रयोजिताः पशुपतिना प्रेरिताः जिघांसन्ति यदि पशुपतिः तान् प्रेरयति तत् पशुपतिः किं तत्र साधारण तस्य मारकत्वं न भवति पशुपतिः तस्य निग्रहेऽपि अनुग्रहः भवति इति परार्थः परयोगदृष्ट्या तस्य मीमांसा एतावता कृतं सूक्ष्मशक्तिवयं ज्ञानम् एतावता परयोगम् एवं परः प्रकाशस्तु सूक्ष्मश्चैवाधनुयोजि अधनुजि परयोगः अस्य ग्रन्थस्य आरम्भे अपि व्याख्यातम्
परयोग आरंभे व्याख्यातं अत्र परयोगः भवति प्रकाशेन सुप्रकाशात्मना अवस्थानं सूक्ष्मः भवति कुंडलिनी इत्यादि विधौ षडाधारेषु मूल आधार कंद हृदय कंठ तालु इत्यादि स्थानेषु 12 स्थानेषु उच्चारः सूक्ष्मः भवति। इदानीं शाम्भवपदे विश्रान्ति प्रबोधेन योगः उक्तः। शाम्भवपदे शाम्भवयोगः प्रोक्तं। तत्र पशूनां हिंसनं नास्ति। योगिनीभ्यः यत् निगृह्यते तत्र मारणादिकं यत् भवति तत् वस्तुतः मारणं नास्ति, किन्तु पशुपाशात् मोक्षयोजनं। तत् साधारणात् यत् यथा मर्त्याः म्रियन्ते अत्यंत मलेभ्यः ये निबद्धाः जन्तवः म्रियन्ते दृढप्ररूढपाषाणां बद्धस्य पुरुषस्य यादृशं मरणं भवति तादृशं मरणं शाम्भवपदे न भवति। सूक्ष्मयोगः किं सूक्ष्मश्चैवाधुनोच्यते। यद्विवारम् आगतं पुरा अस्य किञ्चित् विस्तरः आसीत् तदैव इदानीं किञ्चित् संक्षिप्य उच्यते। सूक्ष्मं शक्तिमयं ज्ञानं ज्ञानशक्त्या तु गम्यते ध्वनिभावानुसारकम्। सूक्ष्मयोगः सूक्ष्मः किं भवति शक्तिमयं ज्ञानं ज्ञानशक्त्या तु गम्यते। सूक्ष्मं यत् ज्ञानं भवति तत् शक्तिमयं ज्ञानं भवति और तत् कथं गम्यते भगवतः तत् ज्ञानशक्त्या गम्यते। अरावरावः अनाहतध्वनि अनुच्चारादिभिः यत् या ध्वनि स्वतः अनपेक्षरवः या ध्वनि अनाहतपूर्ति भवति अरावराविण्याः ध्वनिभावानुसारकं। तत् ध्वनि अष्टौ नादः प्रकीर्तितः अष्टविधा ध्वनिः भवति। यद्वा अन्यत्र नादकारिका प्रवृत्तिषु यत् प्रोक्तं तद् ध्वनिभावस्य अनुसारकं यत् ज्ञानशक्त्या यद् गम्यः शक्तिमयं ज्ञानं तद् भवति सूक्ष्मं योगः। चित्स्फुरता प्रधानं शक्तिमयम् न तु प्राग्वत् शाम्भव प्रकाश विश्रान्त्या। ज्ञानशक्त्या देहादि प्रमात्रता प्रशमनोनुमग्न संविदा गम्यते प्राप्यते। ज्ञानशक्ति ही देहादि प्रमात्रता यत्र प्रशमते तस्मिन् प्रशमावस्थायां संविदाकारतया सुसंविदाकारतया यदवस्थानं भवति तस्मिन् निमज्जनं भवति तेन भावेन शक्तिमयं रूपं गम्यते। न विद्यते रावो मंत्रविशेषोच्चार ध्वनिर्यस्य तात्विक। मंत्रविशेषः उच्चारः तत्र कंठतालवादि संयोगेन वैखरी मध्यमा पश्यन्ति इत्यादि उच्चारः ध्वनिः यत्र न विद्यते यः रावः सहजः निरपेक्ष उच्चारणादि अनपेक्षः सहजनादामर्षः तेन राविण्या प्रोन्मिषत् पराहं विमर्शरूपया तद्ज्ञानं तेन गम्यते। ध्वनेर्नादामर्षस्य भावः सत्ता तदनुसरणं तन्मयी भावं प्राप्तम्। ध्वनिः परावरावराविण्या ध्वनिभावानुसारः सूक्ष्मं शाक्तं ज्ञानं ईदृशं भवति। सिद्धानां सिद्धिदं ज्ञानं खेचर्या पर्युपासते। तज्ज्ञानं सिद्धानां सिद्धिदं ज्ञानं सिद्धाः ये खगेन्द्रादयः सिद्धयः तन्त्रालोके अधीतमस्माभिः 32तमे अध्याये खेचर्याः संविद्गगनचारिण्यो देव्यः। संविद् ये चिद्गगन यद्भवति तदेव तत्रत्या देव्यः परितः तदुपासते तन्मयत्वेन स्फुरन्ति।
ध्वनि ध्वनि इत्यस्य किम् अरावरावराविण्या ध्वनिभावः रावरावरावणीया ध्वनिः भवति सा ध्वनिः खगेन्द्रादिभिः सिद्धेभ्यः और खेचर्या तत् ज्ञानं खेचर्यः पर्युपासते खेचरी चैतन्य चिदाकाशे या शक्तयः स्फुरन्ति देव्यः सन्ति ताभिः ईदृशं ज्ञानम् उपास्यते अज्ञानेनावृतं ज्ञानं पशूनां समलं स्थितं निर्मलेन तु ता दिव्या ज्ञानेनाभिभवन्ति तत् ताः खेचर्यादि दिव्या कीदृश्यः साधारणानां पशूनां यद् ज्ञानम् अज्ञानेन मलपूर्वकं यद् ज्ञानं भवति किञ्चित् ज्ञातृत्वादि मलपूर्वकं मलेन संकुचितं ज्ञानं भवति निर्मलेन तु ता दिव्या ज्ञानेन अभिभवन्ति तं मलपूर्वकं यत् ज्ञानं भवति समलं ज्ञानं निर्मलेन ज्ञानेन ता खेचरी प्रवृतयः दिव्यः ज्ञानेन तं मलम् अभिभवन्ति तथा तं निस्सारयन्ति कथं निस्सारयन्ति यदा प्रबुद्धः सुप्तेन क्रीडति च यतस्ततः मदिरासवपानेन यथैव उन्मादितः क्वचित् क्रीडते ह्यस्वतन्त्रत्वात् बालो वा भ्रम्यति क्वचित् उन्मत्तो वा प्रवक्तेन प्रीयते पशवस्तथा मातृभिर्गुह्यते शक्त्या स्वेन योगबलेन तु जीव आकृष्यते क्षिप्रं पशूनां योगवीर्यता शक्तिः स्वसामर्थ्येन किं करोति यथा प्रबुद्धः सुप्तेन क्रीडते च यतस्ततः प्रबुद्धः कश्चित् प्रबुद्धः सन् प्रसुप्तेन क्रीडति स्वप्ने स्वप्नात् प्रबुद्धः अस्य उद्योतकारेण किं लिखितम् यथा प्रबुद्धः सुप्तेन क्रीडते च यतस्ततः मदिरासवपानेन यथैव उन्मादितः क्वचित् तथा इत्यत्र प्रीड्यन्त इति वचनपरिणामात् युज्यं गुह्यकाः यक्षा भूतमः द्विपासकाः स्वशक्त्या सामर्थ्येन तैः यथा प्रबुद्धः सुप्तेन क्रीडते तथैव यतः तथा मदिरासवपानेन यथैव उन्मादितः क्वचित् क्रीडति यस्वतन्त्रत्वात् बालो वा भ्राम्यति क्वचित् ये मलीमसेन ज्ञानेन अज्ञानेन यद् ज्ञानम् आवृतं भवति समलं ज्ञानं तत् कथं भवति यथा प्रबुद्धः सन् प्रसुप्तः स्वप्नादौ क्रीडते मदिरासोपानेन मदिरादिभिः उन्मादेन विफलः परतन्त्रः भूत्वा चेष्टते क्रीडते हि अस्वतन्त्रत्वात् परतन्त्रः चेष्टते मदिरा तेन मदिरा इत्यनेन उन्मत्तः विवशः सन् चेष्टते यथा बालः बाल्यत्वात् चाञ्चल्यात् भ्रमते उन्मत्तः वा चेष्टते अप्रमत्तः वा चेष्टते तद्वत् ते पशवः अपि एवमेव सन्ति पशवानां ये अज्ञानेन येषां पशूनां ज्ञानम् अज्ञानेन आवृतं तेपि सुप्तोन्मत्तवत् और मदिरादिभिः विफलादिवत् बालादिवत् उन्मत्तवत् यथा ते अन्येन ते विवशाः चेष्टते तद्वत् पशवः अपि मातृभिर्गुह्यते शक्त्या स्वेन योगबलेन तु जीव आकृष्यते क्षिप्रं पशूनां योगवीर्यता एतदेव स्फुटयति तो तेषां ये मातृकाभिः गुह्यकैः स्वेन योगबलेन पशूनां योगवीर्यता योगशक्त्या योगबलेन जीव आकृष्यते एतत् परमव्यक्तं शाश्वतं यशलं ध्रुवं तत्प्राप्य योगमार्गेण प्रविश्य परदेहतः
परो भूत्वा स्वशक्त्या तु जीवं जीवेन वेष्टये। यस्य अस्माकं मन्त्रापि सन्ति अस्माकं क्रमे जीवं प्राणग्रन्थिस्थं गुरु स्वाहा इत्यादि मंत्राः सन्ति। यस्य योगिनी प्रवृत्तयः जीवम् आकृष्य पशूनां योगबलेन जीवम् आकृष्य तं जीवं ये भवता ये अस्याः दीक्षायाः किं विधानं वर्तते तन्त्रसारे योजनिका दीक्षा जी जी स्मर्यते। गुरु शिष्यस्य चैतन्यं हृदयकण्ठतालु आज्ञा इत्यादि स्थानेषु द्वादशान्तं नीत्वा परिशिवेन ऐक्यं स्थापयति। तस्य योजनिका दीक्षा भवति। तद्वद् अत्रापि योजनिका दीक्षावत् तो अत्र गुरुणा न क्रियते। गुरुः यतो हि परमेश्वरः तस्य शक्त्या क्रियते। तस्य विषये अपि तत्र शक्ति दीक्षिता इति लिखितम्। यः एवं शक्तिपातादिभिः अनुगृहीतः स शक्ति दीक्षिता इति मन्त्रः। शक्त्या दीक्षितः। शक्त्या दीक्षिताः योगिनः सर्वापि परमेश्वरशक्तयः सन्ति। मातृभिः गुह्यकैः गुह्यकाः यक्षाः शक्त्या स्वेन योगबलेन तु जीवाकृष्यते क्षिप्रं पशूनां योगवीयता। अच्छा, ये यत् लिखितं स्वशक्त्या गुह्यकाः यक्षाः भूतग्रहादि जीवम् आकर्षयन्ति। जीवम् आकर्षयन्ति। एतदेव स्फुटे जीवम् आकृष्य जीव आकृष्यते क्षिप्रं पशूनां जीव आकृष्यते योगवीर्यतः। और किंतु यत्तत् परमव्यक्तं शाश्वतं निजरन्ध्रुवं तत्प्राप्य योगमार्गेण प्रविश्य परदेहेन तं प्रविश्य परो भूत्वा स्वशक्त्या तु जीवं जीवेन वेष्टयेत्। तस्य वेष्टयेत् इति अत्र किं भवति? अत्र अस्य क्रिया किं कुर्यात् इति, एवं सति किं कुर्यात् इति लिख्यते। तत्त्वार्थचिन्तामणि प्रदर्शित आगमिक गोलकाभ्यास आसादित समस्त तदरसोपलम्भ एव अविकासस्थित्या प्राणाकर्षापकर्षाभ्याम अस्वतंत्रीकृत प्राणबलो योगी पादशाखा ब्रह्म स्वदेहरन्ध्रत एकतरेण तथा गोलकस्थित्यैव परिहृदयं प्रविश्य परो भूत्वा इति तो योगिना एवं करणीयम्। योगिना करणीयम्। ये तत्त्वचिन्तामणि नाम कश्चित् ग्रन्थः वर्तते। तस्मिन् गोलकाभ्यास इति वर्तते। गोलकाभ्यास नाम काचित् तन्त्रप्रक्रिया वर्तते। तेन प्राणस्य आकर्ष अपकर्षाभ्याम् अस्वतन्त्रीकृत प्राणबलो योगी पादशाखा ब्रह्मरन्ध्रत। पादशाखा पादस्य पंच अंगुल्यादिषु तमारभ्य ब्रह्मरन्ध्रपर्यन्तम् एकतरेण पन्था। अथा तत्र पन्थाः सन्ति, बहवः पन्थाः सन्ति। तेषु कमपि पन्थविशेषं मार्गविशेषं स्वीकृत्य गोलकस्थित्या एव ये कदम्बगोलकाकारं ये गोलकस्थितिर्भवति तया परिहृदयं प्रविश्य परो भूत्वा तप्तायः पिण्डवत् संपूर्णं प्रपंचं हृदये संस्थाप्य ब्रह्मरन्ध्रमार्गेण बहिर्नीत्वा संचारो वायुतत्त्वस्थो वायुतत्त्वं च बुद्धिगम् अहंकारगता बुद्धि सचित्तत्वं समाश्रितो इति आम्नाय दृश्या परत्र अहं प्रतीति दार्ढ्ये मात्राशतं स्थित्वा एकशतमात्रा परिमितं तत्र परत्र अहं प्रतीति दार्ढ्ये पराहन्तायां स्थिता मात्राशतं स्थित्वा एकमात्रा तत्र यथोक्त मात्रा इत्यस्य कालध्वा इत्यस्य निरूपणे मात्रा परिमाणम् अस्माभिः दत्तं। तादृश्याः एकशतमात्रा पर्यन्तं स्थित्वा प्राणक्षोभेण तं क्षोभयित्वा प्राणस्य अपकर्ष आकर्ष किम् आकर्ष अपकर्ष कथं करणीयम् इत्यत्र
ज्ञाप्यते। स्वइन्द्रियशक्तिभिः तदिन्द्रियक्रमणपूर्वम् आत्मशक्तिस्वीकृतस्य परस्य शरीरं स्वपरिस्पन्दप्रवृत्तिनिवृत्तिक्रमेण आत्मशरीरीकृत्य जीवं परपुर्यष्टकं जीवेन स्वपुर्यष्टकेन, परपुर्यष्टकं साध्यपुर्यष्टकं जीवेन स्वपुर्यष्टकं योगी शाक्तोपायादिभिः तम अनुगृह्णाति साध्यं स्वशक्त्या इति प्रोन्मिषितशाक्तबलेन सप्राणेन वेष्टयेत् आक्रमेत। तावता गुरुणा किं करणीयं? गुरुः अत्र शाक्तोपाये शक्तिसञ्चारः अत्र प्रमुखं भवति। अस्वतन्त्रः बालः यथा बालः उन्मत्तः सुप्तो स्वप्तः तेभ्यः इमे यथा अस्वतन्त्राः भवन्ति मातृभिः गुह्यके शक्त्याः स्वेन बलेन एतेषां जीवः आकृष्यते, योगबलेन येषां जीवः आकृष्यते पशूनां। तस्य उद्धारः कथं करणीयम् इति तावता मीमांसितम्। स्वशरीरे स्वकीयं किं परं चिन्मयं बलं समाविश्य योग किं कुर्यात्? एवं एभ्यः आकृष्टजीवस्य गुरुः यद्वा सिद्धः साधकः सिद्धः साध्यजीवम् एवं संयोज्य तम आकृष्य आदौ स्वमहिमनि स्थितः स्वमहिम्न संचारः वायुतो संचारो वायुत परत्राहं प्रतीतिदार्ढ्ये अहंकारः अहंकारगता बुद्धि सचित्तत्वं समाश्रितः चित्ते स्थितः चितिः अत्र प्रकृतिर्भवति। आम्नाय दृष्ट्या परत्र अहं प्रतीतिदार्ढ्ये मात्राशतं स्थित्वा परत्र परशरीरे परस्य शरीरं साध्य शरीरे मात्राशतं स्थित्वा एकशतमात्रापर्यन्तं स्थित्वा प्राणक्षोभेण तस्य प्राणं क्षोभयित्वा स्व इन्द्रियशक्तिभिः तदिन्द्रियक्रमणं स्व इन्द्रियशक्त्या तस्य साध्यस्य इन्द्रियस्य आक्रमणं कुर्यात्, तस्य तम् आच्छादयेत्। तस्य अवष्टम्भेन पूर्वम् आत्मशक्ति स्वीकृतस्य परस्य शरीरं तदनन्तरं इदानीं तस्य शरीरात् ये मत्तोन्मत्त इत्यादिवत् और योगिनी इत्यादिभिः यस्य प्राणाः जीवाः अपहृतं भवति आकृष्टं भवति तस्य जीवस्य परस्य शरीरं तस्य शरीरं स्वपरिस्पन्द प्रवृत्तिनिवृत्तिक्रमेण आत्मशरीरीकृत्य तेन तादात्म्यापन्नः भूत्वा जीवं परिपुर्यष्टकम्। तत्र जीवे यत् भवति पुर्यष्टकं परपुर्यष्टकं पुर्यष्टके किं चितिं चित्तं च चैतन्यं चेतनाद्वयमेव च इत्यादिवत् परपुर्यष्टकं जीवेन जीवं परपुर्यष्टकं जीवेन स्वपुर्यष्टकेन स्वकीयेन पुर्यष्टकेन स्वशक्त्या प्रोन्मिषितशाक्तबलेन इदानीम् आक्रमति तदानीं तस्य शाक्तं बलम् उन्मिषति स्वशक्त्या शाक्तबलम् उन्मिषति। तेन उन्मिषतेन शाक्तबलेन स्वप्राणेन वेष्टयेत् आक्रमेत्। किं? परपुर्यष्टकं कथं? स्वपुर्यष्टकेन आक्रम्यतं हृदयस्थं वै अध ऊर्ध्व प्रवेशतः एकीभावं समासाद्य समत्वं तत्र चाभ्यसेत् परम कारणम् आश्रित्य स्वतन्त्रत्वं तदाभ्यसेत्। यदा पुरा साध्या परतन्त्रा आसीत् सुप्तोन्मत्तवत् मदिरोन्मत्तवत् बालक उन्मत्तवत् आसीत्। इदानीं स एव इदानीं स्वपुर्यष्टकेन पर तस्य आक्रम्यतं हृदिस्थं वै अध ऊर्ध्वप्रवेशतः
तम आक्रम्य हृदय संस्थाप्य हृदय स्थितं तम एकीभावं नयेत्। तस्य एकी आसाद्येत एकीभावं समासाद्य समत्वं तत्र चाभ्यसेत्। समत्वं नाम एकीभावं यथा उपदेशादयं वादः ज्ञाते द्वैतं न विद्यते यथा वेदान्तेषु प्रसिद्धं गुरुः स्वात्मतत्त्वं विज्ञाप्य शिष्यं प्रबोध्य पश्चात् कथयति आवयोर्भेदः नास्ति। तद्वत् तस्य स्वकीयेन पुर्यष्टकेन परपुर्यष्टकम् आक्रम्य तत्र हृदयस्थितं कृत्वा हृदये संस्थाप्य अधोर्ध्वप्रवेशे कुण्डलिनी ऊर्ध्वकुण्डलिनी अधःकुण्डलिनी इति रीत्या एकीभावं समासाद्य तत्र किं कुर्यात् समत्वं तत्र चाभ्यसेत्। परं कारणमाश्रित्य स्वतन्त्रं तदाभ्यसेत्। ब्रह्मरन्ध्रपर्यन्तं प्रविश्य तस्य हृदये प्रविश्य साध्यस्य एकीभावं तेन ऐक्यं कुर्यात्। आचार्यः साध्यं एवम् अनुगृह्णीयात्। परं कारणं शाक्तं बलमाश्रित्य तद्ग्रहेण अवष्टभ्य। शाक्तं बलं चेत् शाक्तं बलं भवति। शाक्तं बलम् उन्विषति शाक्तं बलम् उन्विषति शाक्तं बलं कथम् अन्विषति पुनस्य प्रकरणम् आसीत्। इदानीं शाक्तं बलम् आश्रित्य परमं कारणं शाक्तं बलम् आश्रित्य तद्ग्रहेण अवष्टभ्य तत्र च इति परं प्रेरयति। यदेव अहं करोमि तदेव अयं करोतु इति ईदृशं समभ्यसन्। तेन सह केषाञ्चित् मते अस्यैव चुम्बक इति नाम भवति। चुम्बक कश्चित् अयस्कान्तमणिः भवति। यथा अयस्कान्तमणिः चलति तथैव अयः अर्थात् लौहशकलमपि चलति। ईदृशीं दीक्षां यः प्रयच्छति तस्यापि चुम्बक इति नाम भवति। किन्तु अन्यत्र नादृतः। चुम्बकं ज्ञानलुब्धेन चुम्बका ज्ञानलुब्धा भवन्ति। तेन सह ऐक्यम् आसाद्य स्वतन्त्रत्वम् अभ्यसेत् इति जिगमिषुं निरोधयेत्। तिष्ठन्तं गमयेत् इति क्रमेण तं स्वचेष्टावशकं कुर्यात्। यथा पुरा आभिः शाकिनीभिः अभिभूतः गुह्यकादिभिः अभिभूतः यथा परचेष्टां करोति परतन्त्रः चेष्टते स्म तस्य एवं तस्य शक्ति शाक्तं बलम् आश्रित्य तं स्वतन्त्रत्वम् अभ्यसेत्। अर्थात् तं स्वभावं स्वातन्त्र्यभावं नयेत्। आदौ किञ्चित् स्वकीयं स्वयं कुर्यात् तदनन्तरं स्वयं स्वतन्त्रेण कुर्यात्। तिष्ठन्तं गमयेत् इति क्रमेण त्वं स्वचेष्टावशकं कुर्यात्। आदौ स्वचेष्टावशकं कुर्यात् तदनन्तरं स्वातन्त्र्येण स व्यवहरेत्। तदेतदुक्तं गुरुभिः। तत्स्तष्णीयात् विवेद् गच्छेत् तिष्ठेत् सुप्यात् तद्यावत् समासाद्यत सकलचेष्टाः स योगी सम्पद्यते। ततस्तमानयेत् विसृजेत् मोहयेत् उन्मीलयेत् आपूरयेत् विशिष्टं वा स्थानं प्रापयेत्। गुरुणा किं करणीयं तत्र गुरुशिष्यशरीरं प्रविश्य अश्नीयात् पिबेत् तिष्ठेत् सुप्यात् तत्सर्वं कथं करणीयं। यदा बालकः उपनीयते मम हृदयं व्रतं ते ददामि इति उच्यते न वा उपनीयमानः हृदयं व्रतं ददामि इति नाम मम हृदयं व्रतं ते ददामि अर्थात् बालक ब्रह्मचारी पटुवस्थायां यथा मया विवृतं तथैव त्वयापि इदानीं विवृते। तदानीं स्वात्मबुद्धिः क्रियते। इदानीम् अहं ब्रह्मचारी स्थितः ब्रह्मचारी अवस्थायां मया मम गमनं वचनं और शौचाचमनादिकं यथा अहं कुर्वन् आसं तदेव इदानीं त्वयापि क्रियते।
तत्साश्नीयात् पिबेत् गच्छेत् तिष्ठेत् सुप्यात् यावत् तस्य यावत् स स्वतन्त्रः स्वातन्त्र्येण यथोक्तं स्वातन्त्र्येण यथावत् आचरणे स्वतन्त्रः भवति साध्यः शिष्यः तावत् तम् आविश्य भोजन शयनादिकं तावत् कुर्यात् समासाद्य सकल चेष्टा फला संयोगी संपद्यते ततस्तत् समानयेदिति समानयेद विसृजेद मोहयेद उन्मीलयेद आपूरयेद विशिष्टं वा स्थानं प्रापयेत् विशिष्टं स्थानं नाम तस्य पराहन्तां प्रापयेत् व्यापकेन स्वरूपेण शक्त्या शक्तिं सुधारयेत् इदानीं व्यापकेन अथ समावेशबलात् वीर्यभूतां व्यापकताम् आस्थाय स्वशक्त्या तत्प्राणशक्तिं धारयेत् छेदार्थम् आक्षेपेत् व्यापकेन स्वरूपेण स्वशक्त्या तस्य शक्तिं दापयेत् स्वशक्तिं स्वप्राणशक्तिं तत्र व्यापकेन स्वरूपेण स्वयं आत्मनः सर्वव्यापकत्वं परिभाव्य स्वप्राणशक्त्या तस्य शिष्यशक्तिं धारयेत् अर्थात् तं छिन्द्यात् पश्चात् स्वशक्तिं तत्र संस्थाप्य तं चेष्टयेत् तदेतत् सम्पुटिच्छेदार्थम् आक्षेपेत् तदेतत् सम्पुटीकृत्य शक्तिच्छेदं तु कारयेत् शक्ति रूपं ततो देवी सप्तमास्थाय योगवेत् स्वसत्त्वसत्तारूपेण चित्सूर्यत्वेन तापयति विशिष्टं वा किं पुरा यत् उक्तम् आसीत् शक्तिं तु धारयेत् विशिष्टं वा स्थानं प्रापयेत् विशिष्टं स्थानं कथं प्रापयेत् स्वशक्ति रूपं ततो देवी सत्त्वमास्थाय योगवित् शक्ति रूपं प्राणशक्ति प्रधान सत्त्वं परजीवमास्थाय स्वीकृत्य स्वसत्त्वसत्तारूपेण सूर्यत्वेन तापयति चित्सूर्यं भवति यत् अहंकारादि यस्य चित्सूर्यस्य वर्णनं वर्तते सामवञ्जाशिकाय यस्त्वच्चक्षु श्रवणरसना ग्रहणवाणी नृपाणि पायुपस्थस्थितिर्विमनो बुद्ध्यहंकारमुक्ति तिष्ठत्यन्त बहिरपि च जगद्भासयन् द्वादशात्मा मार्तण्डन्तं सकलकर्णाधारमेकं प्रवृत्ति तादृशेन चित्सूर्यत्वेन तापयेत् द्रावयेत्तु परस्थो हि रश्मिभिरर्कवत् परस्थरश्मीन् अत्र रश्मीन् इति सूर्यरश्मीन् भवन्ति साधारणतया सूर्यरश्मयः सन्ति द्वादश रश्मयः भवन्ति सूर्यस्य तान् शिष्य रश्मीन् स्वचित् सूर्यरश्मिभ्यः तापयेत् अर्कवत् द्रावयेत्तु परस्थो हि रश्मिभिरर्कवत् तथापि योगबलात् योजयेत् हृदये सर्वान् शब्दानि इन्द्रियाणि च भूतानि रसभूतानि गुणानि हि सर्वशः अंतःकरणसंघातं गृहीत्वा तत्स्वचेतसः प्रविशेत् तदा योगी पुरमाक्रम्य सर्वतः द्रुतं गृहीतं तत्सर्वं क्षिप्रमात्मस्थमानये एवं योगी साध्यम् आचार्यः योजयेत् हृदये सर्वान् शब्दादीन् इन्द्रियाणि च स्वयोगबलात् योगमार्गेण शब्दादीनि और ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि पंचमहाभूतानि रसभूतानि गुणानि भूतानां शब्दस्पर्शरूप इत्यादि रसभूतानि गुणानि सर्वतः अंतःकरणसंघाते तम् एकलौल्यं प्रापयित्वा तदनन्तरं शिष्य शरीरे
पुरम् आक्रम्य, साध्यपुरम् आक्रम्य साध्यपुरे प्रविश्य शरीरे प्रविश्य तत् प्रविशेत स्वचेतसा तत्र प्रविशेत द्रुतं गृहीतं तत्सर्वं शिष्यशरीरेऽपि तत्सर्वम् आक्रम्य शिष्यशरीरेऽपि प्रविश्य तम् आत्मस्थम् आनयेत्। यथा अत्र उच्यते शाम्भवोपाये शिष्यं मूर्धनम् आघ्राय स्वमिव चिद्रूपं कुर्यात्। आचार्यः शिष्यमूर्धनम् आघ्राय स्वमिव चिद्रूपं कुर्यात्। शिष्यमूर्धनम् आघ्राय स्वमिव चिद्रूपम् एवं कुर्यात्। ये तत्र अधिकृताः न सन्ति शाम्भवोपाये, तेषां कृते ये शाक्तोपायः उच्यते क्षिप्रम् आत्मनिष्ठं कुर्यात्। स्पष्टं भवति न वा? जी जी स्वामी। तत्क्षणादानये जीवो मुद्रामन्त्र प्रयोगतः अनेन विधिना सूक्ष्मं योगी योगं समभ्यसे। ये सूक्ष्म स्थूल योगम् उक्त्वा एतावता सूक्ष्मयोगः उक्तः। तत्क्षणादानये जीवं मुद्रामन्त्र प्रयोगतः। जीवं यः स्वशरीर निस्सरण समये अत्र तत्क्षणादानये तत् मृत्युकाले इति केषाञ्चित् तत्र अर्थः भवति। तत्क्षणात् एकस्मिन्नेव क्षणे मुद्रा मन्त्रप्रयोगतः शरीरम् आनयेत् शरीरे स्थापयेत्। मुद्राणां प्रयोगः मुद्राणां कलङ्किणी तच्छरीराक्रमणे क्रोधना रश्मिलापने लेलिहाना तत्पुरात् निस्सरणे क्षेद। अत्र सर्वासां मुद्राणां यदानीं शरीरात् निस्सरणं भवति तदानीं कलङ्किणी, यदानीं शरीरस्य आक्रमणं भवति तदानीं क्रोधना मुद्रा, तद् रश्म्यादीनां प्रलापनसमये लेलिहाना और पुरात् निस्सरणे खेचरी मुद्रा और सहित प्राप्तौ भैरवी मुद्रा। पुनः एकवारं तत्सम्बन्ध सतत्वं विज्ञान भैरवोद्यते अस्माभिर्दर्शितम्। मन्त्रस्तु पंचपिंडक्षुरिका कालरात्र्या विधानतः श्री गुप्ततन्त्रात् पूर्वादिदृष्टः। ये पंचपिंड क्षुरिका कालरात्रि इत्यादि मंत्राः तन्त्रालोके अपि सन्ति। मन्त्रप्रयोगात् तत्र इत्येव ज्ञातव्यं। मन्त्रप्रयोगेभ्यः और मुद्राणां प्रयोगेण एतावता यत् सूक्ष्मयोगः प्रोक्तं तत् एतावता मंत्र मुद्रा प्रयोगः प्रयोगपूर्वकम् एव एतावत् यत् योगं प्रोक्तं शाक्तं योगं तत् साधयेत्। तत्प्रयोगात् योगिन्यः क्षणात् परजीवम् आनयन्ति। परजीवम् आनयन्ति योगिन्यः। पुरा योगिनीभ्यः जीवः आदृश्यते। शाकिनी प्रवृत्तयः गुह्यकाः पिशाचाः राक्षसाः जीवम् आकर्षयन्ति। तस्य पुनः तस्मिन् स्थापनम् एवं करणीयम्। अनेन विधिना सूक्ष्मं योगी योगं समभ्यसेत् तत्सर्वं प्राप्नुयात् क्षिप्रं सूक्ष्मयोगेन योगवित्। प्रथमम् उक्तदृशा योगमभ्यसेत् ततो योगवित्। सर्वादौ योगस्य अभ्यासः क्व आसीत्? कस्मिन् अङ्गे कस्मिन् अधिकारे आसीत्? सूक्ष्म स्थूल सूक्ष्म परयोगस्य निरूपणम् आसीत् चतुर्थे पंचमे अधिकारे। तो सर्वादौ स्वयं योगाभ्यासं कुर्यात्। तदनन्तरं तेन योगशक्तिः यदानीं बलम् उपजीयते तदनन्तरं योगविद अनेन सूक्ष्मयोगेन तत् सर्वम् इति जीवाकर्षणम् आगमोक्तं सिद्धिबलं क्षेत्रम् आप्नोति। अनेन विधिना सूक्ष्मं योगी योगं समाप्यसेत् तत्सर्वं प्राप्नुयात् क्षेत्रं सूक्ष्मयोगेन योगवित्। सूक्ष्मयोग समाप्यते। एतावता सूक्ष्मयोग। परयोगः प्रसिद्धः परयोगः। इदानीं सूक्ष्मयोगः स्थूलश्चैव अनुगच्छते। पिण्डस्थं तत्प्रयोगेण पिण्डमाकर्षयेत्।
परयोगः भवति केवलं प्रकाशात्मना अवस्थानं, सूक्ष्मयोगः भवति पुर्यष्टकं प्राण इत्यादि सूक्ष्मशरीरं, पुर्यष्टकं सूक्ष्मशरीरम् एव भवति, तत्प्रयोगेण सूक्ष्मशरीरं भवति स्थूलशरीरे पिण्डस्थं स्थूलशरीरगतं पिण्डं मंत्रमुद्रा विधानेन विधिना पांसवेन च ध्यानयोगबलेनैव चुम्बकाद्यङ्गलक्षणैः पातयन्ति न सन्देहः पशुना पाशवं पुरम्। समय गति जाता स्थूलयोगः श्वः अध्येशः, स्थूलयोगं श्वः अध्येशः। जी जी स्वामी जी। इदानीं योगिन्यः ये आत्मरक्षा भवति, यदा हिमालयेऽपि क्वचित् एवं विधा वर्तते, एतादृशं ज्ञानं तु तत्र न भवति। आगमिकाः आगमिकापि न भवन्ति। गूर् इति पदवाच्यानां हिमाचले इमे गूर् इति नामधेयाः भवन्ति। जी गूर् ते परशरीरं प्रविश्य तत्र एवं कुर्वन्ति, तत्र ईदृशं ज्ञानं न भवति, किन्तु यावदर्थं तेभ्यः ज्ञातम्। इदानीं योगिन्याः बलवत्तरा योगिन्यः इदानीं साध्यं रोगिणं जिघांसन्ति, जी तदानीं त्रिविधेन योगेन यादृशी बाधा स्यात्, स्थूलबाधा, सूक्ष्मबाधा, परबाधा, आत्मनः कृते यत् अधिष्ठेयं यत् अनुष्ठेयं योगः तत्पूर्वमेव प्रोक्तम्। जी पुरा स्थूलयागः, सूक्ष्मयागः, परयागः इत्यत्र जी जी प्रोक्तं त्रिविधं योगम्। अत्र स्वयं स्थितः अन्यान् कथम् अनुगृह्णीयात् तत्प्रोक्तं। जिघांसन्ति यदा देवी तदा श्रेयः समाचरेत्। इदानीं त्रिविधेन योगिन् बलवत्तरा योगिन्यः इदानीं जिघांसन्ति रोगिणं वा शिष्यं वा, तदा श्रेयः समाचरेत्। त्रिविधेन योगेन, स्थूलयोगेन, सूक्ष्मयोगेन, परयोगेन एवं श्रेयः समाचरेत्। एतावता स्थूल परयोगेन शिष्यः कथम् अनुगृह्यते, सूक्ष्मयोगेन कथम् अनुगृह्यते, इदानीं स्थूलयोगेन शिष्याणाम् अनुग्रहः कथं करणीयं, हठपशुयुक्त्या छेदास्तैः इति त्रिविधात् योगात् आद्यः प्रकारः पशुर्मुक्तिं ददाति। श्रुत्यैव उक्तं द्वितीय तृतीय योगमोक्षौ वितरत इति अर्थलब्धौ आम्नायान्तरेषु च एतदस्ति इत्याशयेन योगीष्याः अक्षितस्य आगमेषु मृतोद्धारा दीक्ष्यत्वम् उच्यते। प्रथमेन योगेन पशुर्मुक्तिर्भवति, एतद्व्रतं पाशुपतं पशुपाशविमोक्षाय। तृतीये भोगमोक्षौ वितरत। भोगमोक्षौ कस्य भवति, पुत्रकदीक्षाय। आम्नायान्तरेषु च एतदस्ति इत्याशयेन योगेश्या भक्षितस्य आगमेषु मृतोद्धारये योगिनीभ्यः भक्षितं तं विधाय अन्त्येष्टिक्रियायां तन्त्रसारे तु संक्षिप्तं वर्तते, किन्तु श्रीविद्यार्णव परिशिष्टे अन्त्येष्ट्याम् इदानीम् उपासकानां यद्वा श्रीविद्योपासकानाम् अन्त्येष्टिर्भवति, तदानीं तस्य स्थूलं शरीरं योगिनीभ्यः भक्षितम् इति विभावयेत्। एवं परशुराम कल्पसूत्रे परशुराम कल्पसूत्रेऽपि तस्य शरीरं नाम मृदं शरीरं योगिनीभ्यः भक्षितम् इति विभावयेत्। तदनन्तरं तस्य सूक्ष्मपुर्यष्टकस्य उद्धारा संयोजनिका यद्वा छेदनिका बहुविधा दीक्षा अस्माभिः अधीतं तन्त्रसारे।
तादृशी दीक्षां कुर्यात् और अस्य विस्तारः श्वः भविष्यति। स्फटिकरजतवर्णं मौक्तिकीमुक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे ददतं लोककक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तिमीडे। नारायणं नम्यन्ते स्वामी।